यशो देहि दिशो जय विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयेशो देहि दिशो जय प्रचण्डतिर्भग्नि चण्डिके प्रणताय मे रूपं देहि जयेशो देहि दिशो जय चतुर्भुजे चतुर्वक्षसुते परमेश्वरि रूपं देहि जयेशो देहि दिशो जय देहि विशेषपत्तस्काम्बिके रूपं देहि जयेशो देहि दिशो जय हिमाचलसुतानाथ संसुते परमेश्वरि रूपं देहि जयेशो देहि दिशो जय इन्द्राणिपतिसद्भावपूजिते परमेश्वरि रूपं देहि जयेशो देहि दिशो जय देवी प्रचण्ड दुर्दण्ड दैत्यदर्पविनाशिनी रूपं देहि जयेशो देहि दिशो जय देवी भक्तजनोद्दाम दत्तानन्दुर्यम्बिके रूपं देहि जयेशो देहि दिशो पत्नी मनोरमा देहि मनोवृत्तानुसारिणीं तारणीं दुर्संसारसागरसुखलध्वां स्तोत्रं पठित्वा तु मासोदनपठिनर सप्तसप्तशती सङ्ख्या सरवरमां। ॐ श्रीदुर्मस्तु। ओमस्य श्रीकीलकमन्त्रस्य शिवऋषिनक्षुछन्दः श्रीमहासरस्वती श्रीप्रीत्यर्थं सरस्वती पाराङ्गतिविनियोगः। ॐ नमश्चण्डिकायै। ॐ श्रीकीलकमन्त्रस्य विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेयवाचमिशुद्धज्ञानधेयाय त्रिवेदिति विचक्षे श्रेयप्राप्तिनिमित्ताय त्रिवेदिति विचक्षुषे श्रेयप्राप्तिनिमित्ताय सोम सोमाविधारणे सर्वमेतद्विज्ञानज्ञानमण्डनारोगीलकं सोऽभिजमाप्नोति सिद्धं जपतत्परा सिद्धन्तोच्चाटनादीनि वस्तूनि सकलानपि एतेन स्वदां देवी स्तोत्रमात्रं सिद्ध्यति न मन्त्रो नोजं तत्र न तत्र विद्यते विना जापेन सिद्ध्येत सर्वोच्चाटनादिकं समर्पणापि सत्यन्ते लोकशङ्कान्यमहर कृत्वा निमन्त्रयामास सर्वमेव विनं शुभं धर्मचण्डिकाय जगुप्तं चकार सहसन्यसतामिधामनिन्द्रणां सोऽभिचं वा अप्नोति सर्वमेवं संशय कृष्णायामचिदस्यां अष्टम्यां वाचकमयिता ददाते प्रतिगेणाति प्रसीदति तं रूपेण कीलेन महादेवेन किलं योनिशीलामिधायेन नृपति च नित्यं जगत्स्फुटं ज्योतिषगणासोऽपि गन्धर्वो जायते नर न च वापटतस्तस्य वयं कोऽपि जायते नापमृत्योपशं याति मृदुमोक्षमाप्नुयात् यदा प्रारभ्य कुर्वीत न कुर्वाणोपनिश्यति ततो ज्ञातेव सम्पन्नमिदं प्रारभते विधेः सौभागति यज्ञिञ्चित् दृष्टिरेणाजने जाप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुचिकैः भवति समुद्राभिप्रारम्भेन तद् ऐश्वर्यं तत्प्रसादेन सौभाग्यसम्पदा शत्राणि परमोक्षस्तोते सा न किं जनैः। ॐ श्रीदुर्गार्पणमस्तु। ॐ रातीत्यादश्चर्चस्य रात्रिवर्ध्याजोर्षि रात्रिर्देधगतिभिन्नतीमनुपाठे विनियोगः। ॐ रात्रिविग्रहायते पुत्रादिवक्षभिः आदिस्योदिता वर्मप्रामर्त्यानिवदोदिपिन्वदाशाबाधते दिव्यादि अपि दुहास्ते तमः सा नो नद्ययसा भयं निधि यमन विस्मय विषयनमसि धिन्वयः निग्रामास विचित निपद्वन्द्वो निदक्षिणः निसेनाशिदक्तिन यावयवृकं वृकं यवस्तेन मूर्धेतान सुतरः उपमावेपि शुद्धमा कृष्णं रक्तमसिद उकरिणेव यातया उपदेकायि भाकरं गणेश्वरदेदर्दिव रात्रिस्तु श्रीदुर्गार्पणमस्तु। ॐ विश्वेश्वरं जगन्तातिमुक्तिसंहारकार्यमुद्रां भगवतीं विष्णुबलां देश प्रभु ब्रह्मोवाच तं स्वाहा तं सुधा तं विष्टकार असुरात्मिका सुरात्मश्चरणिता मात्रात्मिका अर्धमात्रास्ता नित्यानुचारे त्वमि सन्ध्या साविते त्वं देवी जननी वरा त्वयि धारते विश्वं त्वयि सृजते जगत् त्वयि तद्बालते देवी त्वमत्सन्ति सर्वदा विशिष्टसृष्टिरूपादं सिद्धिरूपाशभरणे तदा सन्निधिरूपादे जगतो जगन्मय महाविद्या महामाया महामेधा महास्मृतिः महामोहाचपति महादेवी महासुरपति सुन्दर सर्वस्य ज्ञानरेखाभिनी कालरात्रि महारात्रि मोहरात्रि दारुणा त्वं श्री स्वामीश्वरी त्वं हरिस्त्वं बन्धर्बोधलक्षणालज्जपुष्टातु श्री त्वं शान्ति शान्तिरेव च कर्मिणी शूलिनी घोरागतिनी जगन्नाथाशनी चापनिवान वृष्णि परिकायदा सौम्या सौमाकारा अपराणां परमात्मैव परमेश्वरी ये च किञ्चित् क्वचित् वस्तु सर्वतः अखिलात्मकेत सर्वस्य या शक्तिः सा त्वं सदा तया त्वया जगत्सृष्टा जगत्प्राणियो जगत्। महाविद्या महाजा महाराजां अदच्चोर्ध्वं च तिर्यक्चाहं रुद्रे वसुविश्वरामि अहमादित्यरुतविश्वदेवैः अहमित्रावरुणां बहुर्मि अहमिन्द्राग्नि अहमश्विनाभौ अहं सोमन्तवश्चारं पूजनं भगं ददामि अहं ब्रह्माणमत प्रजापतिं वदामि अहं ददामि द्रविणविष्मदे सुप्राविजमानसुन्वदे अहं राशिसन्निवसूनां चिकितुषि प्रथमयज्ञानाम् अहं सुवेपि धर्मस्य मूर्धनमयो निरुसप्तसमुद्रे य एवं वेद देवीं सपदमाप्नोति। ते देवा ब्रुवन्न नमो देवी महादेवे शिवाय सतम नमः नमः प्रकृते भद्राणि यथा प्रता स्मृतां तावग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुराणां श्रीत्रिदेवान् देवीं वाचमचर्यं तदेवास्तां विश्वरूप अशुभो वदन्ति सानुमदेशमूर्जं गृहाणां देवनिर्वागस्मानुशुश्रुतेतु कालरात्रिं ब्रह्मदां वैष्णवस्कन्दमातं सरस्वतीं नमः भावनां शिवां महालक्ष्मी च सर्वशक्ति च धीमहि तन्नो देवी प्रचोदयात्। आदित्यर्यजनिष्ठ हिता तव तां देवजनजायत भद्रामृतबन्धव कामो योनिकमला वज्रपाणि गुहावसामदृशभद्र पुनर्वासकलाम् एषा आत्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या पवित्रशोकं धरति। नमस्तेऽस्तु भगवती मातरस्मान् पाहि सर्वदा। सैषा च वसवा सैषा सैषा द्वादशा विद्याः जैषा विश्वे देवा सोमपा सोमपाश्च ऐषा यातु धाना असुरा रक्षांसि पिशाचाक्षा सिद्धाः सैषा सुदृशस्तमांसि सैषा विष्णुरुद्ररूपिणी सैषा प्रजापतिन्द्रमानवः सैषा ज्योतिंशकलाकाशादिकालरूपिणी तामहं प्रणौमि नित्यम्। आवाभारणं देवीं भक्तिमुक्तिप्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवज्यधिकारसंयुतां वेत्रोत्सवन्विताम् अर्धेन्दुलसनं देव्या बीजं सर्वार्थसाधकं देवमेकाचनं ब्रह्मदेव सुतचेतसा ध्यायन्ति परमानन्दमय ज्ञानाम्बुराज वाङ्मय ब्रह्मसूत्रस्मात् षष्ठमतसमन्वितं सूर्यवामशतरबिन्दो संयुक्ताष्टातृतीयकारणं सम्मिश्रो वायुचालयुक्तः यस्य लक्ष्यं नोपलक्ष्यते तस्मात् श्री लक्ष्यस्य चरणं नोपलभ्यते तस्मात् श्री अजायैके सर्वत्र सर्वते सर्वतस्मात् श्री एका एकैव स्वरूपिणी तस्मात् श्री नैका अदैव अज्ञेयानन्दाचार्यैकानैकीति मन्त्रणां मातृका देवी शुद्धानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्य प्रथमास्ति सैषा दुर्गकृत्वा तां दुर्गां दुर्गमां देवी दुराचार्यघातनमां संसारधारिणि इदमथर्वशीर्षं योधीति सर्वजतर्वशीर्षफलमाप्नोति इदमथर्वशीर्षमज्ञात्वा योषं स्थापयति सुदर्शं प्रदत्ताति सोषसिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्यविधि स्मृता दशवारं पठयति सुसति पापमुच्यते अमादुर्गां धरति महादेव्या सायमधि अनुदिवसकृतं पापं नाशति प्रातरधि अनुरात्रकृतं पापं नाशति सायं प्रातःप्रज्ञान पापभवति निशीथे तुरीयसन्ध्यायां रत्नोपासिद्धिर्भवति नूतनायां प्रतिमायां शब्दाद्दिवसा सान्निध्यं भवति प्राणप्रतिष्ठायां शब्दः प्राणप्रतिष्ठा भवति भौमाशून्य महादेवी सर्वशब्दः महामृतं धरति सा महामृतं धरति ईक्षुषस्य दुर्गार्पणमस्तु। ॐ अस्य श्रीरावणमन्त्र सर्वं विष्णु गायत्री शुभछन्दां श्री महाकाली महालक्ष्मी महासरस्वती देवता ऐं बीजं ह्रीं श्रीं क्लीं कीलकं श्री महाकाली महालक्ष्मी महासरस्वती जपे विनियोगः। विष्णुशिभ्यो नमः शीर्षि गायत्री विष्णु महाकाली महालक्ष्मी महासरस्वती देवता विनुर्ति ऐं बीजाय नमः गुह्ये शक्तिनाभादेवक्लीं कीलकाय नमः नाभौ ऐं ह्रीं क्लीं चामुण्डाय विचे ॐ ऐं अङ्गुष्ठाभ्यां नमः ॐ ह्रीं तर्जनीभ्यां नमः ॐ क्लीं मध्यमाभ्यां नमः ॐ चामुण्डानामिकाभ्यां नमः ॐ विजयकनिष्ठिकाभ्यां नमः ॐ ऐं ह्रीं चामुण्डाय करतलकरपृष्ठाभ्यां नमः ॐ ऐं मध्याय नमः ह्रीं षष्ठे स्वां क्लीं शिखाय चामुण्डाय कवचाय ॐ विश्वेन्द्र चामुण्डाय विजयस्त्राय पृष्ठ ॐ ऐं नमः शिखाय ॐ ह्रीं नमः दक्षिणनेत्रे ॐ क्लीं नमः नेत्रे ॐ चां नमः दक्षिणकर्णे ॐ भूं नमः वामकर्णे ॐ डां नमः दक्षिणनासापुटे। सहस्रकोटि ॐ ह्रीं मम क्रीं चीं नमः गुह्ये। ॐ ऐं प्राच्यै नमः ॐ ऐं आग्नेयै नमः ॐ दक्षिणायै नमः ॐ ह्रीं नैऋत्यै नमः क्लीं प्रतीच्यै नमः क्लीं वायव्यै नमः चामुण्डावतीच्यै नमः ॐ चामुण्डाय नमः ॐ चामुण्डाय ऊर्ध्वाय नमः चामुण्डाय भूम्यै नमः। खड्गं चक्रगदेषु चापपरिघां शूलं भूषुण्डिं शिरां शङ्खां सन्दधतीं करे श्रीनयनां सर्वाङ्गभूषां नीलादशकां सेवे महाकालिकां यामासौत्सविदेहरौ कमलजो हन्तुं मधुं केशवम् अक्षसगरशृङ्गदेषु गुलिशं पद्मां धनुष्कुञ्जिकां दण्डां शक्तिमशिं च जन्मजलजं घण्टां सुराभजनं शूलं पाशसुदर्शने च ददति नाननां सेवे शैलवरदिनी विरमः लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकं हस्ताब्जै ददतीं गणान्तविकस शीतां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतां आधारभूतामहं पूर्वामन्त्रसरस्वती मनुभजे शुम्भादिदेव्याधिनी। ॐ ऐं ह्रीं लक्ष्मालिकाय नमः। ॐ भावाय भावाय सर्वशक्तिस्वरूपिणे चतुर्वर्गस्वैनस्तन्मां मे सिद्धभव। ॐ अभिघ्नं कुरु महालेदं गृह्णामि दक्षिणकरे जपकाले सिद्ध्यर्थं प्रसीद मम सिद्धये। ॐ लक्ष्मालाधिपतिशुद्धिं देहि देहि सर्वमङ्गलसाधनी साधय साधय सर्वसिद्धिं परिकल्पय परिकल्पय मे स्वाहा। काम करो, वो थंबनेल भेजो ना एक पंचम दिन का भेजो। आज कहाँ पहुँचे अच्छा पंचम थंबनेल भेजो वेबसाइट पर। अच्छा चलो बना देता हूँ मैं। ॐ गयादिगयगोत्रितं विहारासमर्पितं च सिद्धिर्भवतु मे देवी तत्साधर्मेश्वरि श्रीदुर्गारूप ॐ वृद्धमध्यमुद्रचैत्रणं ब्रह्मविष्णुरुद्रार्ष श्रीमहाकाली महालक्ष्मी देवता गन्धाशाकम्बरी भीमाशक्तिका दुर्गा ब्राह्मण्यो बीजानि अग्निवायु सूर्य तत्त्वानि विज्योत सामवेदाध्यानानि सकलकामनासिद्धे श्री महाकाली महालक्ष्मी सरस्वती देवता प्रकृति विनियोगः। ॐ गणेश्वर गदनी जगन्नाथ शंकिनी चापणि भानुभूषणी प्रगादमुष्टाव्यानः ॐ शरणपायिनो देवाय गणचाम्बिके घण्टाशरणपाय चापजनस्नि च दर्शनी भयानः ॐ प्राचार्यपति चामजनके लक्ष्मी ब्राह्मणरत्न सूर्यसुन्दरदेश्वरी मध्यमाभ्यानः ॐ नेत्ररूपाणि त्रैलोक्योच्चरन्ते कायानि च तद्गुणते रक्षास्मासभव अनामिकाभ्यानः खड्गशूलगदादीयानि च श्रद्धेऽम्बिके करबल्लसङ्गीनिते रस्मान् सर्वदा रक्षकाभ्यानः ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिमयिते व्यवस्थायिते करदर्गविष्ठाभ्यानः ॐ गणेशूलिनी घोरा गगनी जगन्नाथ शङ्किनी चापणी वाणपुषि प्रगायदाध्याय नमः। ॐ सूर्यनपाहि नो देवाय गणचाम्बिके घण्टासुरनपाहि च अब्जं च सरसे स्वाहा। ॐ राजं बृहस्पति चां च रक्षणे ब्राह्मणात्मशूलसुन्दरदेश्वरि शिखाय भज। ॐ सौम्यानि यानि रूपाणि त्रैलोक्य विचरन्ते यानि च घोराणि तैरसास्वासं कवचाय। ॐ घटकृष्णपदादीयानि च रत्नाम्बिके करबलसंगीते रस्मान् सर्वदा नेत्रद्रावुष। ॐ सर्वस्वरूपे सर्वेश सर्वशक्तिस्वरूपे व्यवसायिनो देवी दुर्गे देवी नो सहस्रवे विनियोगः। खड्गं चागगदेशु चापपरिहां शूलं शून्यं शिरं शङ्खं हरो कमल जो हन्तुं मधुं कैरवम्। ॐ नमः शण्डिकाय वै मार्गण्डेवाय सावणि सूर्योदय मनुगतिते समः निशामय तदुत्पत्ति विस्तराद्गतमा महामानुभावेन तमनन्द्रादिवासौ महाभागसावनितनिवरवेः स्वाशिषेन्द्रे गुरुं चैतुरसमुद्भवः बाबुषत्रभो भूमागोलामितंस्ता तस्य दैर्वद्युतमतिप्रवदण्डनान्यसदिरुते ततः सुपर्मायतनिषदिशादिभवदाक्रान्तसमाभागस्तदाभिः सोमेन स्वजय। श्रीं तोय वर्षेण तोय दत्तस्य तद्देवी। सर्वत्रं जगाम दुर्गां वाणी यन्त्रं जयवाद्रं जयचतनुसन्देवशब्दं Gracias.